चत्तारि मङ्गलमर्यन्तामङ्गलं सिद्धामङ्गलं सावमङ्गलं केवली प्रणतोदम्बोमङ्गलं। चत्तारि लोतमा लोतमा सिद्धा लोतमा सावलोतमा केवली प्रणतमोलोतमा। चत्तारि शरणं भवजामि, अनन्ते शरणं भवजामि, सिद्धे शरणं भवजामि, सावो शरणं भवजामि, केवली प्रणतमो शरणं भवजामि। ॐ ह्रीं अनादि मूलमन्त्रेभ्यो नमः। सर्व शान्तिं तुष्टिं पुष्टिं कुरु कुरु। આ વાસ્તવિક જ્ઞાનાची। ॐ अप चक्रे चक्रे झुं झुं शान्तिं तुष्टिं पुष्टिं कुरु कुरु स्वाहा। ॐ नमो भगवतो भद्रमाण द्विसहस्रचक्रं ज्वलन्तं गच्छम् आयासं पायालं लोयाणं भूयाणं जैवा विवादिवा कमळेवा रंगळेवा रायंगळेवा सर्व जीव सत्तां अपराजितो भवतु रक्ष रक्ष स्वाहा। इति वर्धमान मन्त्रेण सर्वेच्छां भवतु सदास्तु, शान्तिर्भवतु सदास्तु, कान्तिर्भवतु सदास्तु, स्मृति भवतु सदास्तु, कल्याण भवतु सदास्तु, रत्नात्रय भवतु सदास्तु, समाधि सुखं च भवतु सदास्तु। ॐ ह्रीं अरहं मुख कमल निवासिनी पाप मल क्षयं करी सुत ज्वाला सहस्र प्रज्वते सरस्वती तव भक्ति प्रसादा मम पाप विनाशनं भवतु सदास्तु। छां छीं छू छौ छा क्षीर धवले अमृतं संभवे बम बम रौं रौ स्वाहा। सरस्वती भक्ति प्रसादा सुज्ञान भवतु सदास्तु। ॐ भूर्भुवः अरहं नमः सर्व शान्तिं कुरु कुरु। ॐ भूर्भुवः अरहं नमः सर्व शान्तिं कुरु कुरु स्वाहा। ॐ भूर्भुवः अरहं नमः सर्व शान्तिं कुरु कुरु स्वाहा। ॐ नमो अरते भगवते वृक्षिणादोस्मद्रव्यतेजो मूर्ते नमः। श्री शांतिनाथाय महावीरेन्द्राय शांतिकराय सर्वविघ्न विनाशनाय सर्वरोगापदुनाशनाय सर्वपरकृत छद्रोनाशनाय सर्वक्षामनां विनाशनाय। ॐ राम ह्रीं रुद्रा अस्या उषा नमः। परम पूज्य आचार्य भगवान गुरुदेव विराग सागर संघ उपाध्याय मुनि किशोर सागर मुनि मुनि सागर संघ श्री निसंग जैन सुनीता जैन स्वास्थ्य तिरुनगर निवासी श्री आशीष जैन स्वास्थ्य लखनऊ श्री निधि जैन पंकज जैन कैलिफोर्निया श्री रोमिया जैन ऋतु जैन सोनीपत सपरिवार। श्रीमान सचिन जैन, संदीप जैन, आशीष जैन, नितिन जैन, लोकेश जैन, अनुज जैन, संदीप जैन सहपरिवारा उपस्थित सर्वजना सहपरिवारा। श्रीमती वंदना जैन गुड़गांव स्वास्थ्य हेतु समस्त अभिषेक शांति धारा करने वाले, देखने वाले, सुनने वाले नगरवासी, देशवासी, राष्ट्रवासी, विश्ववासी अनेकान्हं लघु संदेशिका निर्माण कार्यार्थं महामारी कोरोना अनेक प्रकार रोग सोपद सर्व सिद्धिम श्री महावीर जन्म कल्याणक महोत्सव सानंद संपन्नम सर्वकार्य सर्व शांतिं तुष्टिं पुष्टिं कुरु कुरु स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं नमः सर्विमा सर्व शांतिं तुष्टिं पुष्टिं कुरु कुरु स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं नमः सर्विमा सर्व शांतिं तुष्टिं पुष्टिं कुरु कुरु। ओम क्लीं श्रीं क्लीं ऐं नमः नमः सर्वे सर्वशान्तिं तुष्टिं पुष्टिं कुरु कुरु। ओम ह्रीं अरं अस्यावसा नमः स्वाहा। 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 ओम ह्रीं अरं अस्यावसा नमः। राजेश जैन, सरोज जैन, स्वास्थ्य लाभ हेतु समस्त समाज, समस्त भक्तगण समाज सर्व शांति तुष्टिं पुष्टिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं ऐं अर बं बं मं मं हं हं सं सं तं तं पं पं झं झं झीं झीं छिं छिं द्रां द्रां नीं नीं द्रा द्रावै नमोऽर्ते भगवते श्रीमते पवित्रजले सिञ्चामि नमः स्वाहा। ओम ह्रीं श्रीमन्तं भगवन्तं कृपात् विश्वादि महावीर पर्यन्तं चतुर्वती तंकर परम जल आज्ञा नामादि जम्बूद्वीप क्षेत्रे आरखंडे भारत देशे दिल्ली क्रांति रोहिणी गोरखपुर बिहार महावीर जिनालय भीम नंबर 2550 विक्रम संवत 2081 मासो मासे वैशाख मासे कृष्ण पक्षे तिथि चतुर्थी दिन रविवार को मुनियाजलि सिञ्चामि नमः स्वाहा। सम्पूजिकानां प्रतिपादकानां।